शिष्याः, अद्य एकादशी अस्ति। आदिनम् उपवासं कर्तुं भवतां कष्टं भवेत्। अतः अहम् एकैकं कदलीफलं ददामि। तत् फलं भवन्तः खादन्तु, परन्तु खादनसमये कोऽपि न पश्यति। तादृशं प्रदेशं गत्वा खादन्तु। अस्तु गुरुवर्य, तथैव भवतु। कनक, त्वमपि आगच्छ, फलं स्वीकुरु। इदं फलं कुत्रचित् खाद, यत्र कोऽपि न पश्यति। अस्तु गुरुवर्य, तथैव करोमि। एतत् फलम् अहं कुत्र खादामि? आश्रमस्य पृष्ठतः गत्वा वृक्षस्य अधोभागे उपविश्य फलं खादामि। तत्र कोऽपि न पश्यति। अहम् आश्रमस्य अट्टे उपविश्य खादामि। तत्र कोऽपि न पश्यति। अहं नारिकेलवृक्षस्य उपरि उपविश्य फलं खादामि। गुरुवर्य, एतत् फलस्य भक्षणसमये कोऽपि न पश्येत् इति उक्तवन्तः। अहम् इदानीं कुत्र गत्वा खादामि? आगच्छन्तु शिष्याः। सर्वे फलं खादितवन्तः वा? समीर, भवान् फलं कुत्र खादितवान्? गुरुवर्य, अहम् आश्रमस्य पृष्ठतः गत्वा वृक्षस्य अधोभागे उपविश्य फलं खादितवान्। तत्र कोऽपि न आसन्। रे समीर, तत्र वानराः पश्यन्ति किल? नारायण, भवान् फलं कुत्र खादितवान्? गुरुवर्य, अहम् आश्रमस्य अट्टे उपविश्य फलं खादितवान्। रे नारायण, तत्र मूषकाः पश्यन्ति किल? श्रीराम, भवान् फलं कुत्र खादितवान्? गुरुवर्य, अहं गोव्रजे फलं खादितवान्। तत्र कोऽपि न आसन्। रे श्रीराम, तत्र गावः पश्यन्ति खलु? गोविन्द, भवान् फलं कुत्र खादितवान्? गुरुवर्य, अहं देवालयस्य पुष्करिण्याः अन्तः उपविश्य फलं खादितवान्। रे गोविन्द, तत्र मीनाः भवन्ति, ते पश्यन्ति किल? रङ्गनाथ, भवान् फलं कुत्र खादितवान्? गुरुवर्य, अहं नारिकेलवृक्षस्य उपरि उपविश्य फलं खादितवान्। तत्र कोऽपि न पश्यति खलु? अस्तु। भोः कनक, भवान् फलं कुत्र खादितवान्? गुरुवर्य, अहं फलं न खादितवान्। यत्र कुत्रापि अहं गच्छामि चेदपि सर्वत्र ईश्वरः मामेव पश्यतीव भासते स्म। अतः अहं फलं न खादितवान् गुरुवर्य। अरे, अद्भुतमेतत्। एषः तु श्रेष्ठः भगवद्भक्तः। शिष्याः ज्ञातवन्तः वा? वयं यत्किमपि कुर्मः चेदपि भगवान् सर्वत्र सर्वं पश्यति। अतः वयं भगवतः इष्टं कार्यमेव कुर्मः, तथैव जीवामः।
यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति. सर्वेषां शुभं भवतु. ಧನ್ಯವಾದः. ರಂಜನವಾದ ನಾಟಕವನ್ನು ಪ್ರದರ್ಶಿಸಿದ ಧ್ರುವ ಪರಿಸರದ ಮಕ್ಕಳಿಗೆ ಅಭಿನಂದನೆಗಳು. ನಾಟಕವನ್ನು ನಿರ್ದೇಶಿಸಿದ ಶ್ರೀಯುತ ಬಾಲಚಂದ್ರರವರಿಗೆ ಅಭಿನಂದನೆಗಳು.